दिग्दर्शनं श्रीमती आभा अभ्यंकर तथा च श्रीमती श्रद्धा कुलकर्णी महोदया। पर्यावरणपूरकं नेपथ्यं श्रीमान सुरेश्वर गंटेवार महोदय तथा च स्पर्श मोरे कक्षा नवमी। नेपथ्य सहाय्यं घनिका मोरे, जाह्नवी जावळकर, श्रिया शेळके कक्षा अष्टमी। रंगमंच सहाय्यं भूमिका सातपुते, आर्या बापट, अक्षया तांदळे, रसिका कादबाने कक्षा अष्टमी। संगीतं श्रीमती आभा अभ्यंकर महोदया तथा अन्वी भंडारी कक्षा नवमी। प्रकाश योजना शुभ्रा याळगी कक्षा नवमी। पात्र परिचयः मोहनः राही पोहनेरकर कक्षा षष्ठी। गोपालः अन्वी असोदेकर कक्षा षष्ठी। गुरुदेवः अनुश्री नांदे कक्षा नवमी। माता श्रुती नाईक कक्षा नवमी। रघुः सई साळुंके कक्षा नवमी। प्रथमः छात्रः स्वरा भोकरे कक्षा सप्तमी। द्वितीयः छात्रः ओवी वायाळ कक्षा षष्ठी। तृतीयः छात्रः इरावती मुळ्ये कक्षा षष्ठी। चतुर्थः छात्रः साजिरी जोशी कक्षा सप्तमी। पंचमः छात्रः दर्शना शिंदे कक्षा नवमी। मित्राणि, सः अस्ति सर्वत्र, सः अस्ति सर्वं, सः सर्वं करोति। कः अस्ति सः? सः कथं प्राप्तव्यः? पश्येम लघुनाट्यं भक्त्या लभ्यः। पश्य त्वदर्थै मया किम् आनीतं? किमस्ति? ओहो, प्रतिदिनं समानं। मातः शुष्कं भक्तं खादित्वा अहं क्लान्तः विरक्तः। मम मित्राणि पायसं, पूरिकाः, लड्डुकान् खादन्ति। अहं च सर्वदा शुष्कं भक्तं चर्वामि। वत्स, न एतत् शुष्कं भक्तम्, एतत् मह्यं भगवान् अददात्। तस्यायं प्रसादः। एतत् खादित्वा त्वं बलवान् भविष्यसि, महान् भविष्यसि। कौसौ भगवान् किं करोति? कुत्र वसति मातः? सः अस्माकं सर्वं, सः सर्वत्र अस्ति, सर्वं करोति, तेनैव वयं जीवामः। अहं तु तं कदापि न पश्यामि। यदि त्वं द्रष्टुमिच्छसि तर्हि एकदा अवश्यं द्रक्ष्यसि। अधुना खाद। मातः, कीदृक् सुस्वादु भोजनं त्वं न खादिष्यसि? अद्य मम भोजनस्य इच्छा नास्ति, त्वमेव खाद। तव आनन्देन मम उदरं पूर्यते। यदि गुरुः मम पुत्रं शिष्यरूपेण स्वीकुर्यात्, कथं सः एकलः अस्मिन् घोरवने यातायते कुर्यात्? यदि कोऽपि हिंस्त्रपशु, व्याघ्रः, भल्लुको वा अभिद्रवेत्, हे भगवन्, त्वमेव अस्य रक्षकः। मातः, पश्य, कीदृक् सुन्दरं पुष्पं, सुन्दरोऽयं चित्रलः। आम्, अतिसुन्दरं पुष्पं। चल, विलम्बः भवति। अद्य तव पाठारम्भदिनं। त्वं पठिष्यसि। महाज्ञानी
महाविद्वान भविष्यसि। नमस्ते गुरुदेव। नमस्ते। अहं स्वपुत्रं भवतः सकाशे विद्यार्जनाय त्यक्तुमिच्छामि। अहं दरिद्रा ब्राह्मणी। दुःखमय संसारे अयं मम एकमेव सुखनिधानम्। एषः मम जीवनं। किं भवान् इमं स्वीकरिष्यति? दरिद्राणां गुरुरेव शरणम्। अवश्यम् इमं स्वीकरिष्यामि। वत्स, इतः प्रभृति त्वं मया सह अत्रैव तिष्ठ। नहीं मातः नहीं, अहं त्वां विना कुत्रापि न स्थास्यामि। इद्रुहटः न कर्तव्यः। गुरुः यद् वदति तत्तव मङ्गलाय त्वयात्र स्थातव्यम्। नहीं मातः। गुरुदेव एषः न शृणोति। कानिचित् दिनानि सः पठनात् परं गृहं प्रति गच्छति। परं सः अध्ययनसमाप्तिपर्यन्तम् अत्रैव स्थास्यति। अस्तु, त्वम् अधुना गच्छ। पाठान्ते तं गृहं प्रेषयिष्यामि। गुरुदेव सः एकलः कथं गृहं गमिष्यति? भगवान् सर्वत्र, सः तस्य रक्षकः। वत्स, अहं गच्छामि। त्वं परमागच्छ। पुनर्दर्शनाय। भगवान् त्वां रक्षतु। सुदिनं सर्वेभ्यः। सुदिनं गुरुदेव। वत्स, किं ते नाम? वद वत्स, तव नाम किं? मोहनः। मोहनः, अतिसुन्दरं नाम। तत्र गत्वा उपविश। अद्य वयं सरस्वती प्रार्थनां करिष्यामः। नमामि शारदां देवीं वीणापुस्तकधारिणीं। विद्यारम्भं करिष्यामि, प्रसन्ना भव सर्वदा। प्रियशिष्याः, सप्ताहादनन्तरं सरस्वती पूजा। तदर्थं सर्वा व्यवस्था कर्तव्या। तदर्थं तदा पूजार्थं यः यद् आनेतुमिच्छति स तदानयेत्। मा विलम्बध्वम्। गुरुदेव, अहं पुष्पाणि आहरिष्यामि। साधु। अहं बृहल्लट्टुकान् आनेष्यामि। अवश्यम् आनय। अहं कदाचिदं घृतम् आनेष्यामि गुरुदेव। अहं तण्डुलान् आनेष्यामि। साधु। गुरुदेव, अहं मधुराणि फलानि आहरिष्यामि। अहं पूजनार्थं सर्वं सिद्धं करोमि गुरुदेव। गुरुदेव, अहं किम् आनयेयम्? त्वं वत्स, त्वं किमपि न आनय। सर्वे किमपि अर्पयिष्यन्ति, अहं किमर्थं न? अस्तु वत्स, त्वं किञ्चित् दुग्धम् आनय। अवश्यम् आर्य, अवश्यम्। मातः, मातः। किं जातं वत्स? किं जातं? कुतः कम्पसे? कुतः क्रन्दसि? कस्त्वम् अताडयत्? वद वत्स, वद। मातः, वने कोऽपि भयङ्करजन्तुः मामन्वधावत्। अहं वेगेन अधावम्। कथमपि रक्षितः मातः। मा क्रन्द, क्षुधितोऽसि। आगच्छ, भोजनं कुरु। मातः, अहं घोरवने एकलः न गमिष्यामि। मम बहु भयं भवति। तर्हि कस्त्वया सह गच्छेत्? अहं तु गृहं त्यक्त्वा गन्तुं न शक्नोमि। सर्वैः सह कोऽपि गच्छति एव। कस्यापि पिता, कस्यापि भ्राता, कस्यापि बन्धु। मम त्वां विना कोऽपि नास्ति। आम् आम्, अवश्यमस्ति। मम सह गोपालपुत्रः, तव गोपालभ्राता अस्ति। अतिमधुरभ्राता। गोपालभ्राता? सः कः?
अहं त्वां द्रष्टुमिच्छामि। सः सर्वत्र अस्ति, किन्तु त्वदर्थै सः तस्मिन् वने प्रतीक्षति। अहं तु तं न पश्यामि। त्वं स्वभ्रातरम् आह्वय, तदा सः आगमिष्यति। अन्यथा कथं? मम भ्राता अस्ति, अहं न जानामि। मातः, अधुनैव गत्वा त्वां द्रक्ष्यामि। नहि वत्स, न अधुना। रात्रिः सञ्जाता। अधुना स्वपिः। श्वः प्रभाते यदा वने गच्छसि तदा आह्वय, सः निस्सन्देहम् आगमिष्यति। माता उदत्, मम गोपालभ्राता वने वसति। यदि आह्वयामि, सः अवश्य आगमिष्यति। गोपालभ्रातः, गोपालभ्रातः, अहं त्वाम् इच्छामि। त्वम् आगच्छ भ्रातः। भ्रातः, अन्धकारमये वने मम भयं भवति। रक्ष मां भ्रातः। भ्रातः, भ्रातः। मोहन, एषः अहं। कुत्र भ्रातः? इतो मोहन। मोहन, भ्रातः कुतः विलम्बसे? मम भयं भवति। वत्स, यदाहं त्वया सह अस्मि तदा न किमपि भयम्। अहं तु त्वया सह खेलामि। निश्चयेन। आम्, अधुना पाठशालां प्रति चल। नहि भ्रातः, अहं त्वया सह खेलिष्यामि। तव वंशीवादनं श्रोष्यामि। अहं त्वां विना कुत्रापि न गमिष्यामि। मोहन, त्वया पाठशाला गन्तव्या एव। नहि भ्रातः। किञ्चित् खेल, परं द्रक्ष्यामः। मोहन, मां धर। पाठात् परं माम् आह्वय, अहम् आगमिष्यामि। पुनर्दर्शनाय भ्रातः। मातः, पश्य, मया सह कः आगतः? कः आगतः? गोपालभ्राता। गोपालभ्राता? कुत्र? अत्र एव आसीत्। कुत्र गतः सः? वत्स, त्वं स्वप्नलोके असि। नहि मातः, अहम् अत्रैव आसीत्। अस्तु, क्षुदितस्याः भोजनाय प्रस्तुतो भव। जानासि, श्वः सरस्वती पूजा। अहं गुरुवे किञ्चिदं दुग्धम् अर्पयितुमिच्छामि। किन्तु कथं? गृहे तु किमपि नास्ति। नहि मातः, अहं दुग्धमिच्छामि। कुतः गोपालभ्रातरं न प्रार्थयसे? आम्, अहं विस्मृतमासीत्। भ्रातः, मोहन, भ्रातः, गुरुः पूजार्थं किञ्चिदं दुग्धम् अर्पयितुमिच्छामि। दुग्धं दीयात्। त्वं तु मयि नैव स्नियसि, मातरि एव स्नियसि। नहि भ्रातः, अहं त्वाम् अत्याधिकं स्निहामि। त्वं तु दुग्धार्थं प्रथमं मातरम् अवदः, तत्परं मां वदसि। अहं विस्मृतमासीत्। किन्तु अहं त्वयि बहु स्नियामि। पूर्वम् एव मया त्वदर्थे दुग्धमानीतं। पश्य। भ्रातः, कथं त्वया मम प्रयोजनं ज्ञातम्? अहं सर्वं जानामि। अधुना शीघ्रं चल। रघु,
त्वं कुरु। मया दुग्धम आनीतं गुरुदेव। गुरुदेव, मया पुष्पाणि आनीतानि। साधु रघो। गुरुदेव, अत्र तण्डुलाः सन्ति। साधु पेयं देहि। घृतं गुरुदेव। साधु। गुरुदेव, मया मधुराणि फलानि आनीतानि। अस्तु। किं जातं? कुतः क्रन्दसि? लज्जा न भवति? तावत् वयस्ता सन्नपि शिशुवत् क्रन्दसि? मया दुग्धम् आनीतं गुरुदेव। तावता अल्पेन दुग्धेन किं भविष्यति? स्वल्पं दुग्धं तत्रापि कियान् कोलाहलः। रघो रघो, अस्य दुग्धं गृहीत्वा एकस्मिन् पात्रे स्थापय। आं गुरुदेव। नमामि शारदां देवीं वीणापुस्तकधारिणीं विद्यारम्भं करिष्यामि प्रसन्ना भव सर्वदा। किमेतत् पश्यामि गुरुं कथयामि। देव, मोहनस्य दुग्धं कुत्र स्थापयेयं? किं कल्पसि? मोहनस्य दुग्धं सर्वाण्यपि पात्राणि पूरयति। पश्यामि तावत् मम सम्मुखे एकस्मिन् पात्रे पूरय। ओहो, पात्रं पूरितं, किन्तु पात्रे अधुनापि दुग्धं वर्तते। वत्स, मा क्रन्द, कुतः त्वया दुग्धम् आनीतम्? मम गोपालभ्राता मह्यं दुग्धम् अददात्। सः वने वसति। गोपालभ्रातः, कः सः? सः अनाथानां नाथः, पतितानां पाता, भक्तानां भगवान्, मम गोपालभ्राता। गुरुदेव, अद्य मोहनस्य दुग्धनिर्मितं पायसम् अद्भुतमासीत्। न केवलम् अद्भुतं, सर्वोत्तमपि। धिकस्मात् कथमस्माभिः तस्य अपमानः कृतः? पायसवत् मधुरोऽयं बालः। आम्। पुनर्दर्शनाय। वत्समोहन, अहमद्य त्वया सह गमिष्यामः। अहं तव गोपालभ्रातुः दर्शनमिच्छामि। अवश्यम् आर्य, चलतु मया सह। भ्रातः, शीघ्रम् आयाहि। कुतः विलम्बसे भ्रातः? मोहन, मोहन, तव तु अद्य भयं नास्ति। त्वम् एकलः नासि। मां किमर्थम् आह्वयसि? एकल एष केन सह वदति? भ्रातः, मम गुरुदेव त्वां द्रष्टुमिच्छति। गुरुदेव, आगतो मे भ्राता, पश्यतु। कुत्र अस्ति सः? अहं तु किमपि न पश्यामि। अत्र वर्तते। कुत्र? भ्रातः, किमर्थं खेलसि? मम गुरवे दर्शनं देहि। अस्तु, तव या इच्छा। भगवान् भक्ताधीनः। गुरुदेव, मम भ्राता दृश्यते न वा? नहि वत्स, अस्मिन् वारे केवलम् उज्ज्वलप्रकाशमेव पश्यामि। भ्रातः, एतत् किम्? वत्स, अहं तव सकाशम् आगच्छामि, यतोहि त्वं शुद्धः, तव प्रेम विशुद्धं। त्वं मयि सर्वभावेन स्निह्यसि, परन्तु तव गुरोः हृदयं सन्देहेन पूरितम्।
कस्यापि न शुद्धं त्वत्कारणत् सः इमं प्रकाशं द्रष्टुं शक्नोति अयं प्रकाशः तं सन्मार्गेण नेष्यति धन्योऽस्मि धन्यः त्वं वत्स धन्यः तव महिमा इतः परं नाहं तव गुरुः अपि तु त्वमेव मम गुरुः हे दिव्य प्रकाश स्वरूप मम हृदयं सदा शुद्धं कुरु तव अग्निं सदा ज्वालय सा त्वाम् आह्वयतु सत्यं वत्स अद्य तव सान्निध्येन कृतकृत्यः अहम् सार्थकं मम जीवनम् भ्रातः